ఇదంతా చేతులు పట్టుకోండి, జనం రాకుండా చేతులు పట్టుకోండి అన్న, చేతులు పట్టుకోండి. అన్న చేతులు పట్టుకోండి అన్న. చెప్తానే ఉన్నారు. కొంచెం పక్కన आवाहयामि समर्पयामि हस्तयोः अर्घ्यं समर्पयामि पादयोः वाद्यं समर्पयामि दुग्धादिं समर्पयामि स्नानं समर्पयामि अन्नं समर्पयामि यज्ञं समर्पयामि विविधार्थवर्षितां समर्पयामि श्रीगन्धः समर्पयामि पुष्पालिकां समर्पयामि पुष्पैः पूजयामि केशवाय नमः ओं नारायणाय नमः ओं माधवाय नमः गोविन्दाय नमः विष्णवे नमः मधुसूदनाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः विजयकेशाय नमः पद्मनाभाय नमः दामोदराय नमः गङ्गरनाय नमः वासुदेवाय नमः ऋषयामि नीराजनान्तरं चतुर्भाजमणिं समर्पयामि नमस्करोमि నమస్కారం.